त्रयोदशोऽध्यायः। अर्जुन उवाच प्राकृतिं पुरुषं चैव क्षेत्रं क्षेत्रज्ञम् एव च एतत् वेदितुम् इच्छामि ज्ञानं ज्ञेयं च केशव। श्रीभगवानुवाच एदं शरीरं कौन्तेय क्षेत्रम् इति अभिधीयते एतद् यो वेत्ति तं प्राहुर्क्षेत्रज्ञः इति तद्विदा। क्षेत्रज्ञानं च मां विद्धि सर्वक्षेत्रेषु भारत। क्षेत्रज्ञयोर्ज्ञानं यद्यज्ञानं मतं मम यत्क्षेत्रं यच्च यदृक् च यद्विकारी यतश्च स्यात् स यो यत्प्रभवश्च तत्समासेन मे शृणु। ऋषिभिर्बहुधा गीतं छन्दोभिर्विविधा पृथक् ब्रह्मसूत्रपदश्चैव हेतुमद्भिर्विचिन्त्यता। महाभूतानि अहङ्कारो बुद्धिरव्यक्तम् एव च इन्द्रियाणि दशाख्यं च पञ्चचेन्द्रियगोचरा। इच्छा देशा सुखं दुःखं संघातश्चेतनाधृतिः एतत् क्षेत्रं समासेन साविकरम् उदारतम्। अमानित्यम् अदम्भित्वम् अहिंसा शान्तिरर्जवम् आचार्योपासनं शौचं धैर्यम् आत्मना विनिग्रहः। इन्द्रियार्थेषु वैराग्यम् अहंकार एव च जन्म मृत्यु जरा व्याधि दुःख दोषानुदर्शनम्। आसक्तेरनाभिष्वङ्गा पुत्रदारागृहादिषु नित्यं च समचित्त्वम् इष्टानिष्टोपपातेषु। मयि चानन्ययोगेन भक्तिरव्याभिचारिणी विविक्तदेशसेवित्यम् आरतिर्जान संसदि। अध्यात्मज्ञाननित्यत्वम् तत्त्वज्ञानार्थदर्शनम् एतत् ज्ञानम् इति प्रोक्तम् अज्ञानं यत् अतो अन्यथा। ज्ञेयं यत् तत् प्रवक्ष्यामि यज्ञानावामृताश्नुते अनादिमत्परं ब्रह्म न सत्तन्नास्यदुच्यते। सर्वथा पाणिपदं तत् सर्वतोषि शिरोमुखं सर्वथा श्रुतिमाल्लोके सर्वम् आवृत्य तिष्ठति। सर्वेन्द्रियगुणाभासं सर्वेन्द्रियविवर्जितम् आसक्तं सर्वबृहच्चैव निर्गुणं गुणभोक्तृ च। बहिरन्तश्च भूतानाम् आचरं चरम् एव च सूक्ष्मत्वात् अविज्ञेयं दूरस्थं चान्तिके च तत् अविभक्तं च भूतेषु विभासक्तम् एव च स्थितम्। भूतावृतश्च तज्ज्ञानं ज्ञातेषु प्रभविष्णु च ज्योतिषाम् अपि तज्ज्योतिस्तामसा परम् उच्यते। ज्ञानं ज्ञेयं जनागम्यं हृदि सर्वस्य विश्रितम् इति क्षेत्र तथा ज्ञानं ज्ञेयं चोक्तं समासतः। मद्भक्ता एतद्विज्ञान मद्भावो योपपद्यते। प्राकृतिं पुरुषं चैव विधि अनादि उभावपि वैकारं च गुणं चैव विद्धि प्रकृति संभवान्। कार्यकारणकृतत्वे हेतु प्रकृति उच्यते। पुरुषः सुख दुःखानां भोक्तृ हेतुरुच्यते। पुरुषः प्रकृतिस्थो हि भुङ्क्ते प्रकृतिजन्गुणान् कारणं गुणसङ्गोऽस्य सदसद्योनिजन्मसु उपद्रष्टानुमन्तश्च पार्थभोक्ता महेश्वरा। परमात्मेति चापि उक्तो
देहेऽस्मिन् पुरुषा परा। यो एवं वेत्ति पुरुषं प्रकृतिं च गुणैः सह सर्वथा वर्तमानोऽपि न स भूयाभिजायते। ध्येयात्मात्मानि पश्यन्ति केचित् आत्मानम् आत्मना अन्ये सांख्येन योगेन कर्मयोगेन च परे। अन्ये त्वम् एवम् अजानन्तः श्रुत्वा नेभ्यः उपासते तेऽपि चरितारन्ति एव मृत्युं श्रुतिपरायणाः। यवत् सञ्जायते किञ्चित् सत्त्वं स्थावरजङ्गमम् क्षेत्रक्षेत्रज्ञसंयोगात् तद्विद्धि भरतर्षभ। समं सर्वेषु भूतेषु तिष्ठाहं परमेश्वरं विनश्यत्स्व अविनश्यन्तं या पश्यति स पश्यति। समं पश्यन् हि सर्वत्र समावसिष्ठम् ईश्वरं न हि नस्ति आत्मनात्मानं ततो याति परं गतिं। प्रकृत्येव च कर्माणि क्रियमाणानि सर्वशः यः पश्यति तथात्मानम् अकर्तारं स पश्यति। यदा भूता पृथग्भावम् एकस्थम् अनुपश्यति तथा एव च विस्तारं ब्रह्म सम्पादये तथा। अनादित्वं निनागुत्वं परमात्मयम् अव्ययम् शरीरस्थोऽपि कौन्तेय न करोति न लिप्यते। यथा सर्वागतं सौक्ष्म्यात् अक्षसं नोपलिप्यते सर्वत्र अवतिष्ठो देहे तथात्मा नोपलिप्यते। यथा प्रकाशयति एका कृष्णं लोकम् इमं रवि क्षेत्रं क्षेत्री तथा कृष्णं प्रकाशयति भारत। क्षेत्र क्षेत्रज्ञयोरेवम् अंतरं ज्ञानचक्षुषा भूता प्रकृति मोक्षदं च ये विदुर्यन्ति ते परम्। ओम तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे प्राकृति पुरुष विवेकयोगो नाम त्रयोदशाध्यायः। ओम तत्सत्। अथ चतुर्दशोऽध्यायः। श्रीभगवानुवाच परं भूया प्रवक्ष्यामि ज्ञानानां ज्ञानमुत्तमं यत् ज्ञात्वा मुनयः सर्वे परं सिद्धिम् इतो गता। इदं ज्ञानम् उपाश्रित्य मम सत्यम् इदम् अगता। सर्गेऽपि नोपलभ्यन्ते प्रलये न व्यतन्ति च। मम योनिर्महद्ब्रह्म तस्मिन् गर्भं ददाम्यहम्। सम्भवा सर्वभूतानां ततो भवति भारत। सर्वयोनिषु कौन्तेय मृत्यो या सम्भवन्ति तासां ब्रह्मा महद्योनिरहं बीजप्रदापिता। सत्त्वं रजस्तम इति गुणा प्रकृति संभवा निबध्नन्ति महाबाहो देहे देहिनम् अव्ययम्। तत्र सत्त्वं निर्मलतत्त्वात् प्रकाशकम् अनामयम्। सुखसंगेन बध्नाति ज्ञानसंगेन चानघ। रजो रजात्मकं विद्धि तृष्णासंगसमुद्भवम्। तिं निबध्नन्ति कौन्तेय कर्मसंगेन देहिनाम्। तमस्त्व अज्ञानजं विद्धि मोहनं सर्वदेहिनां। प्रमादालस्य निद्राभिः तं निबध्नन्ति भारत। सत्त्वं सुखे संजयति राजा कर्माणि भारत। ज्ञानम् आवृत्य तु तमा प्रमादे संजयति उत। राजस्तमश्च विभूय सत्त्वं भवति भारत। राजा सत्त्वं तमश्चैव
तमसत्त्वं रजस्तथा सवाद्वारेषु देहेऽस्मिन् प्रकाश उपजायते ज्ञानं यदा तदा विद्यात् विवृद्धं सत्त्वम् इति उत लोभा प्रवृत्ति आरम्भा कर्माणाम् असमास्पृहा राजसी एतानि जयते विवृद्धे भारतसवा अप्रकाशो प्रवृत्तिश्च प्रमाद मोह एव च तामसी एतानि जयन्ते विवृद्धे कुरु नन्दना यदा सात्वे प्रवृद्धे तु प्रलयं याति देहभृत् तदोत्तमाविदां लोकान् अमलान् प्रतिपद्यते राजसी प्रलयं गत्वा कर्मसङ्गेषु जायते तथा प्रलीनस्तमसि मूढयोनिषु जायते कर्मणाशु प्रतस्यायुः सात्विकं निर्मलं फलं राजसस्तु फलं दुःखम् अज्ञानं तामसा फलं सत्त्वात् संजायते ज्ञानं राजसो लोभ एव च प्रमाद मोह तमसो भावतो ज्ञानम् एव च ऊर्ध्वं गच्छन्ति सत्त्वस्ता मध्ये तिष्ठन्ति राजसा जघन्यगुणवृत्तिस्था अधो गच्छन्ति तामसा नैन्यं गुणेभ्यः कर्तारं यदा दृष्टानुपश्यन्ति गुणेभ्यश्च परं वेति मद्भावं सोऽधिगच्छति गुणान् एतान् अतीतात्रीन् देहि देहान् समुद्भवाम् जन्म मृत्यु जरा दुःखे विमुक्तो अमृतम् अश्नुते अर्जुन उवाच कैर्लिङ्गेऽस्त्रीन् गुणैस्तेतान् अतीतो भवति प्रभो किम् आचरा कथं चैतं त्रीन् गुणान् अतिवर्तते श्रीभगवानुवाच प्रकाशं च प्रवृत्तिं च मोहम् एव च पाण्डव नादेष्टि सम्प्राप्तानि नानिवृत्तानि काङ्क्षति उदासीनावत् असीनो गुणेभ्यो न विचल्यते गुणा वर्तन्त एति त्वं योऽवतिष्ठति निन्गते समा दुःखा सुखा स्वस्था समालोष्टमा कञ्चना तुल्या प्रिया प्रियो धीरास् तुल्या निन्दात्मा संस्तुति मानापमानयो तुल्या तुल्यो मित्रारिपक्षयो सर्वारम्भा परित्यागी गुणातीता स उच्यते मां च यो विचारेण भक्तियोगेन सेवते सा गुणान् समातीत्यान् ब्रह्मभूयाय कल्पते ब्राह्मणोऽपि प्रतिष्ठातम् अमृतस्य यस्य च शाश्वतस्य च धर्मस्य सुख्याय निकानिस्तस्य च ॐ तत्सत् इति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे गुणत्रय विभागयोगो नाम चतुर्दशोऽध्यायः। ॐ तत्सत्। Let's start. अथ पञ्चदशोऽध्यायः। श्रीभगवानुवाच ऊर्ध्वमूलम् अधः शाखम् अश्वत्थं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवेत् अधश्चोर्ध्वं प्रशस्तस्य शाखा गुणा प्रवद्धा विषया प्रवाला अधश्च मूलानि अनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके न रूपम् अशेयतलोपदत्यते नान्तो न चादि न च सम्प्रतिष्ठा अश्वत्थम् एनं सुविरुद्धमूलम् असङ्गशस्त्रेण दिदेन चित्वा तथा पदं तत्परिमार्गितव्यम् यस्मिन् गता न निवर्तन्ति भूया तम् एव चाद्यं पुरुषं प्रपद्ये यथा प्रवृत्ति प्रशस्तपुराणी निर्माणमोहाजितसङ्गदोषा अध्यात्मनित्य विनिवर्तकामा गन्धे विमुक्ता सुखदुःखसंधे
गच्छन्ति अमूढा पदम् अव्ययं तत् न तद्भाष्यते सूर्यो न शशाङ्का न पावका यत् गत्वा न निवर्तन्ते तद्धाम परमं मम ममेवांशो जीवलोके जीवभूता सनातना मनश्चेन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरं यदवाप्नोति यच्चापि युग्मतेश्वरः गृहीत्वैतानि संयाति वायुर्गन्धानि वाशयत् श्रोत्रं चक्षुस्पर्शनं च रसनं ग्रहणम् एव च अधिष्ठाय मनश्चायं विषयान् उपसेवते उक्रमन्तं स्थितं वापि भुञ्जानं सा गुणान्विता विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषा यतन्तो योगिनश्चैनं पश्यन्ति आत्मन्यवस्थितं यतन्तोऽपि अकृत्मानो नैनं पश्यन्ति अचेतसा यद् आदित्यागतं तेजो जगद्भाष्यते अखिलं यच्चन्द्रमासि यच्चाग्नौ तत्तेजो विधिमामकाम् गामविश्य च भूतानि धारयामि अहम् ओजसा उष्णामि चौदसी सर्वा सोम भूत्वा रसात्मका अहं वैश्वानरो भूत्वा प्राणिनां देहम् आश्रिता प्राणापान समायुक्ता पचामि अन्नं चतुर्विधम् सर्वस्य चाहं हृदि सन्निविष्टो मदा स्मृति ज्ञानम् अपोहनं च वेदेश्च सर्वे अहम् एव वेद्यो वेदान्तकृत् वेदविद् एव चाहम् द्वौ इमं पुरुषा लोके क्षरश्चक्षर एव च क्षर सर्वाणि भूतानि कुतस्थो क्षर उच्यते उत्तमा पुरुषस्त्वन्या परमात्मेति उदारता यो लोकत्रयम् अविश्या विवर्ति अव्यय ईश्वरा यस्माशनम् अतीतोऽहम् अक्षरत् अपि चोत्तमा अतोऽस्मि लोके वेदे च प्रतीतः पुरुषोत्तमा यो माम् एवासामूढो जानाति पुरुषोत्तमा स सर्वविद् भजति माम् सर्वभावेन भारता इति गुह्यतमं शास्त्रम् इदम् उक्तं मया नघा एतद् भूत्वा बुद्धिमान् स्यात् कृतकृत्यस्य च भारत ओम तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे पुरुषोत्तम योगो नाम पंचदशो अध्यायः। ओम तत्सत्। अथ षडशो अध्यायः। श्री भगवानुवाच अभयं सत्त्वसंशुद्धिर् ज्ञानयोगा व्यवस्थितैः दानं तमश्च यज्ञश्च स्वाध्यायः ताप अर्जवम् अहिंसा सत्यम् अक्रोधस्य त्यागः शान्ति अपैशुनम् दया भूतेषु अलोलुप्त्वम् मर्दावम् हिरिराचपलम् तेजा क्षमाधिति शौचम् अर्होदाति मानिता भवन्ति सम्पदं दैवीम् अभिजातस्य भारत दम्भो दर्पो अभिमानश्च क्रोधः पौरुषम् एव च अज्ञानं च विजातस्य पार्थ सम्पदम् आसुरीम् दैवी सम्पद् विमोक्षाय निबन्धान्यसुरीमिर्मता मा शुचा सम्पदं दैवीम् अभिजातोऽसि पाण्डवा द्वौ भूता स्वर्गलोकेऽस्मिन् दैवा आसुर एव च दैवो विस्तारसा प्रोक्ता आसुरं पार्थ मे शृणु प्रवृत्तिं च निवृत्तिं च जनाना विदुरासुरा न शौचं नापि चाचारो न सत्यं तेषु विद्यते असत्यं प्रतिष्ठं ते जगत् आहुरनीश्वरम् अपरास्परा सम्भूताम् किमन्यत् कामहेतुकम् एतं दृष्टिम् अवस्तभ्य नस्तात्मानो अल्पबुद्धया प्रभवन्ति उग्रकर्माणा क्षयाय जगतो हिता कामम् आश्रित्य दुष्पूरम् दम्भमाना मदन्विता
मोहात् गृहीत्वसाग्राणान् प्रवर्तन्ते शुचिव्रता चिन्ताम् अपरिमयम् च प्रलयन्तम् उपाश्रिता कामोपभोगपरमा एतावत् इति निश्चिता आशा पाशाशतेर्बद्धा कामक्रोधपरायणा ईहन्ते कामभोगार्थम् अन्येनार्था सञ्चयान् इदम् आद्या मया लब्धम् एवं प्राप्स्ये मनोरथम् इदम् अस्तिदम् अपि मे भविष्यन्ति पुनर्धनम् असौ माया हता शत्रु अनिष्ये च परम् अपि ईश्वरो अहम् भोगी सिद्धोऽहं बलवान् सुखी आद्यो अभिजानावन् अस्मि कोऽन्योऽस्ति सदृशो मया यक्षे दास्यामि मोदिष्य इति अज्ञानविमोहिता अनेकचित्तविभ्रान्ता मोहजला समावृता प्रसक्ता कामभोगेषु पतन्ति नरकेषु च आत्मसम्भाविता स्तब्धा ध्यानमानमदन्विता यजन्ते नाम यज्ञस्ते दम्भायज्ञाविधिपूर्वकम् अहङ्कारं बलं दर्पं कामं क्रोधं च संश्रिता माम् आत्मा परादेहेषु प्रद्विषन्तो अभ्यासूया तन् अहं द्विषतः क्रूरान् संसारेषु नराधमं क्षिपामि अजस्रम् अशुभान् आसुरव एव योनिषु आसुरीं योनिम् अपन्ना मूढजन्मानि जन्मनि माम् अप्राप्येव कौन्तेय यतो यान्ति अधमं गतिम् त्रिविधं नरकस्येदं द्वारं नाशनम् आत्मना कामं क्रोधस्ततो लोभस्तस्मादेतत्त्रयं त्यजेत् एतद्विमुक्त कौन्तेय तमोद्वारे स्त्रिभिः नरा आचरति आत्मना श्रेयस्ततो याति परं गतिम् यशास्त्रविधिम् उत्तस्य वर्तते कामकारका न च सिद्धिम् अवाप्नोति न सुखं न परिं गतिम् तस्मात् शास्त्रं परमनं ते कार्याकार्यव्यवस्थितौ ज्ञात्वा शास्त्रविधोक्तं कर्म कर्तुम् इहरसि ओम तत्सत् इति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे द्वैवासुर संपाद विभोगयोगो नाम षोडशोऽध्यायः। ओम तत्सत् अथ सप्तदशोऽध्यायः। अर्जुन उवाच ये शास्त्रविधिम् उत्सृज्य यजन्ते श्रद्धान्विता तेषां निष्ठा तु का कृष्णा सत्त्वम् अहो रजस्तमा। श्रीभगवानुवाच त्रिविधा भवति श्रद्धा देहिनां सा स्वभावजा सात्विकी राजसी चैव तस्मात् ते सितां शृणु। सत्त्वानुरूप सर्वस्य श्रद्धा भवति भारत। श्रद्धामयोऽयं पुरुषो यो यच्छन्त्र स एव सा। यजन्ते सात्विका देवान् यक्षा राक्षंसि राजसा प्रेतान् भूतागणश्चान्ये यजन्ते तामसा जना। आशास्त्राभिहितं घोरं तप्यन्ते ये तपोजना दम्भाहंकार संयुक्ता कामरागा बलान्विता कर्षयन्ता शरीरस्थं भूताग्रामम् अचेतसा मां चैवन्ता शरीरस्थं तान् विद्धि असुरान् निश्चयान्। आहारस्त्व अपि सर्वस्य त्रिविधो भवति प्रिया यज्ञस्तपस्तथा दानं तेषां भेदम् इमं शृणु। आयुस्सत्त्वा बालोरज्ञा सुखा प्रीति विवर्धना रस्या स्निग्धा स्थिरहृदया आहारा सात्विका प्रिया। कटौ अम्ला लवनाति उष्णा
तीक्ष्णा रुक्षा विधाहिनाम् आहारा राजश्रेष्ठा दुःखा शोकामया प्रभा यथा यामं गता रासं पूतिपर्युषितं च यात् उच्छिष्टम् अपि चामेद्यं भोजनं तामसा प्रियम् आपालांक्षिभिर्यज्ञो विद्धि दिष्टो यजीजते यस्तव्यम् एवेति मनः समाधान्ता सात्विका अभिसन्धया तु फलम् दम्भार्थम् अपि चैव यात् ईज्यते भारता श्रेष्ठा तं यज्ञं विद्धि राजसं विद्धिहीनम् अश्रद्धानं मन्त्रहीनम् अदाक्षिणं श्रद्धाविराहितं यज्ञं तामसं परिचक्षते देवा द्विजा गुरु प्रज्ञा पूजानां शौचम् अर्जवम् ब्रह्मचर्यम् अहिंसा च शारीणां ताप उच्यते अनुद्वेगाकरं वाक्यं सत्यं प्रियाहितं च यात् स्वधायाध्यासनं चैव वन्मायं ताप उच्यते मनः प्रसादा संयत्वं मौनम् आत्मा विनिग्रह भावा संशुद्धिरेति तत् तपो मानसम् उच्यते श्रद्धया पारया प्राप्तं तपस्तत्त्रिविधं नरे अफलाकाङ्क्षिभिर्युक्ते सात्विकं परिचक्षते सत्कर्माणपूजार्थं तपोदम्भेन चैव यात् क्रियते तत् इह प्रोक्तं राजसं चलम् अध्रुवम् मूढाग्राणात्मनो यद्यात् पीडाया क्रियते तपः पारस्यत्साधनार्थं वा तत्तामसम् उदारतं दातव्यम् इति यद्दानं दीयते कृपाकारिणे देशे काले च पात्रे च तद्दानं सात्विकं स्मृतम् यत्तु प्रत्युपकार्थानं फलम् उद्दिश्य वा पुनः दीयते च परिक्लिष्टं तद्दानं राजसं स्मृतम् आदेशकाले यद्दानम् अप्रत्यभ्यस्य च दीयते असत्कृतम् अवजानातं तत्तामसम् उदारतम् ॐ तत् इति निर्देशो ब्राह्मणस्त्रिविधा स्मृता ब्राह्मणस्तेन वेदश्च यज्ञश्च विहिता पुरा तस्मात् ॐ इति उदाहृत्य यज्ञदानतपक्रिया प्रवर्तन्ते विधोक्नोक्ता सततं ब्रह्मवादिनां तद् इति अनाभिसन्ध्यया फलं यज्ञतपक्रिया दानक्रियश्च विविधाः क्रियन्ते मोक्षकाङ्क्षिभिः सद्भावे साधुभावे च सद् इति एतत् प्रमुच्यते प्रशस्ते कर्माणि तथा सच्चत्वा पार्थ युज्यते यज्ञे तपसि दाने च स्थिता सत् इति चोच्यते कर्मश्चैव तत् अर्थीयम् सद् इति एव विधीयते अश्रद्धया भूतं दातं तपस्तप्तं कृतं च यात् असत् इति उच्यते पार्थ न च तत्प्रेत्यो नो ह्यः ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे श्रद्धात्रय विभागयोगो नाम सप्तदशोऽध्यायः ॐ तत्सत् अथ अष्टादशोऽध्यायः अर्जुन उवाच सन्न्यासस्य महाबाहो तत्त्वम् इच्छामि वेदितुम् त्यागस्य च ऋषिकेश पृथक् केशि निषूदन श्रीभगवानुवाच काम्यानां कर्मणां न्यासं सन्न्यासं कावयो विदुः सर्वकर्मफलत्यागं प्रभुस्त्यागं विचक्षणा
त्रजं दोषाविवत्येके कर्म प्राहुर्मनीषिणा यज्ञदाना तपा कर्म न त्याजम् इति चापरे निश्चयं शृणु मे तत्र त्यागे भारत सातमा त्यागो हि पुरुषा व्याघ्रा त्रिविधा सम्प्रकीर्तिता यज्ञदान तपा कर्म न त्याज्यं कार्यम् एव तत् यज्ञो दानं तपश्चैव पावनानि मनीषिणाम् एतानि अपि तु कर्माणि संगं त्यक्त्वा फलानि च कर्तव्यानीति मे पार्थ निश्चितं मतम् उत्तमम् नियतस्य तु सन्न्यासा कर्माणो नोपपद्यते मोहात् तस्य परित्यागस्तामसा परिकीर्तिता दुःखम् एति एव यत्कर्म कया क्लेशा भयात् त्यजे सा कृत्वा राजसं त्यागं नैव त्यागफलं लभेत् कार्यं तु एव यत्कर्म नियतं क्रियते अर्जुन संगं त्यक्त्वा फलं चैव सा त्यागा सात्विको मता न देष्टि अकुशलं कर्म कुशलेनानुसज्जते त्यागी सत्त्वा समाविष्टो मेधावी छिन्न संशया नहि देहावृता सख्यं त्यक्तुं कर्माणि अशेषतः यस्तु कर्म फलत्यागी स त्याजति अभिधीयते अनिष्टम् इष्टं मिश्रं च त्रिविधं कर्मणा फलं भवति अत्यागिनं प्रेत्य न तु सन्न्यासिनं क्वचित् पञ्चाधिकानि महाबाहो कारणानि निबोध मे सांख्ये कृतन्ते प्रोक्तानि सिद्धये सर्वकर्मणाम् अधिष्ठानं तथा कर्ता कारणं च पृथग्विधं विविधश्च पृथक् चेष्टा दैवं चैवात्र पञ्चमम् शरीरावान् मनोभिर्यत् कर्म प्रारभते नरा न्यायं च वा विपरीतं वा पञ्चते तस्य हेतवा तत्रैवं साति कर्तारम् आत्मानं केवलं तु या पश्यति अकृता बुद्धिवान् न च पश्यति दुर्मति यस्य न कृतत्वो भुवा. Let's repeat it one more time. 17th, one more time, all again. यस्य न कृतो भावो बुद्धिर्यस्य न लिप्यते हत्वापि सा इमान् लोकान् न हन्ति न निबध्यते ज्ञानं ज्ञेयं परिजाता त्रिविधा कर्म चोदना कारणं कर्म कर्तेति त्रिविधा कर्म संग्रह ज्ञानं कर्म च कर्ता च त्रिदैवा गुणभेदता रोचते गुणसंख्याने यथा वा शृणुतानि अपि सर्वभूतेषु येनैकं भावम् अव्ययम् ईक्षते अविभक्तं विभक्तेषु यज्ञानं विधि सात्विकं पृथक्त्वेन तु यज्ञानं नानाभावं पृथक्विधान् वेति सर्वेषु भूतेषु तज्ज्ञानं विधि राजसम् यत्तु कृष्णात्वत् एकस्मिन् कार्ये सक्तम् अहेतुकम् तथात्वार्थवत् अल्पं च तत्तामसम् उदारितम् नियतं संगारहितम् अरागाद्वेषात् कृतम् आबालप्रेप्सुना कर्म यत्सात्विकम् उच्यते यत्तु कामेप्सुना कर्म साहंकारेण वा पुनः क्रियते बहुलायासं तद्राजसम् उदारतम् अनुबन्धं क्षयं हीप्सम् अनपेक्षा च पौरुषम् मोहात् आरभते कर्म यत्तु तामसम् उच्यते मुक्ता संगो नहं वादी धृति उत्साह समान्विता सिद्धि असिद्धयो निर्विकारा कर्ता सात्विका उच्यते
रागी कर्मा फला प्रेप्यो लुब्धो हि स्मात्मका शुचि हर्षो शोकान्विता कर्ता राजसा परिकीर्तिता अयुक्ता प्रकृता स्तब्धा सात्सो नैष्कृत्योकुलसा विशदि दीर्घा सूत्री च कर्ता तामस उच्यते बुद्धिर्भेदं दिदेश्चैव गुणास्त्रिविधं शृणु प्रोचामानम् अशेषेण पृथक्त्वेन धनञ्जय प्रवृत्तिं च निवृत्तिं च कार्याकार्ये भया भवे बन्धं मोक्षं च ये वेति बुद्धि सा पार्थ सात्विकी यया धर्मम् अधर्मं च कार्यं चाकर्यम् एव च अर्थात् प्रजानाति बुद्धि सा पार्थ राजसी अधर्मं धर्मम् इति या मन्यते तामसावृता सर्वार्थान् विपरीतंश्च बुद्धि सा पार्थ तामसी नित्याया धरयन्ते मनापानाद्या योगेन व्याभिचारिण्या धृति सा पार्थ सात्विकी यया तु धर्मा कामार्थान् धित्या धार्यन्ते अर्जुना प्रसंगेन फलाकांक्षी धृति सा पार्थ राजसी यया स्वप्नं भयं शोकं विषादं मदम् एव च न विमुञ्चन्ति दुर्मेधा धृति सा पार्थ तामसी सुखं त्वा इदानीं त्रिविधं शृणु मे भारतसभा अभ्यासात् रमते यत्र दुःखान्तं च निगच्छन्ति यत्तत् अग्रे विषम् एव परिणामे अमृतोपमम् तत्सुखं सात्विकं प्रोक्तम् आत्मा बुद्धि प्रसादजम् विषयेन्द्रिया संयोगात् यत्तत् अग्रे अमृतोपमम् परिणामे विषमम् एव तत्सुखं राजसं स्मृतम् यत् अग्रे चानुबन्धने च सुखं मोहनम् आत्मना निद्रालस्य प्रमोदार्थं तत्तामसम् उदारतम् न तत् अस्ति पृथ्वीं त्वा देवी देवेषु वा पुनः सात्वं प्रकृतिजैर्मुखं यद् एभिः स्यात् त्रिभिर्गुणे ब्राह्मणा क्षत्रिया विषं शूद्राणां च परन्तप कर्माणि प्रविभक्तानि स्वभाव प्रभवैर्गुणे शमोदमस्तप शौचं शान्ति अर्जवम् एव च ज्ञानं विज्ञानम् अशिष्टं ब्रह्म कर्म स्वभावजं शौर्यं तेजोदितिर्दाक्ष्यं युद्धे चापि अपलायनं दानम् ईश्वराभवश्च क्षत्रं कर्म स्वभावजं कृषि गोरक्षा वाणिज्यं वैश्यकर्म स्वभावजं परिचर्यात्मकं कर्म शूद्रायापि स्वभावजं स्वे स्वे कर्माण्यभिरता संसिद्धिं लभते नरा स्वकर्मानिरता सिद्धिं यथा विन्दन्ति तच्छृणु यथा प्रवृत्ति भूतानां येन सर्वम् इदं ततं स्वकर्माणा त्वम् अपचार्य सिद्धिं विन्दन्ति मानवा श्रेयान् स्वधर्मो विगुणा परधर्मास्व अनुष्ठिता स्वभावनियतं कर्म कुर्वन्नाप्नोति किल्बिषाम् सहजं कर्म कौन्तेय सादोषम् अपि न त्यजेत् सर्वारम्भा हि दोषेण धूमानगिरिः एवावृता असक्ता बुद्धि सर्वत्र जितात्मा विगता स्पृहा नैष्कर्म्य सिद्धिं परमं संन्यास्यादि गच्छति सिद्धिं प्राप्तो यथा ब्रह्मा तथाप्नोति निबोध मे समासेनेव कौन्तेय निष्ठा ज्ञानस्य या परा बुद्धया विशुद्धया युक्तो धृत्यात्मनां नियमं च शब्दादीन् विषमयं त्यक्त्वा रागद्वेषो वियुधस्य च विविक्ता सेवी लघवासी
यथा वाक्काया मानसा ध्यानयोगा परो नित्यं वैराग्यं समुपाश्रिता अहंकारं बलं दर्पं कामं क्रोधं परिग्रहं विमुच्य निराममं सन्तो ब्रह्म भूयाय कल्पते ब्रह्मभूता प्रसन्नात्मा न शोचति न कांक्षति समः सर्वेषु भूतेषु मद्भक्तिं लभते परम् भक्त्या माम् अभिजानाति यावान् यश्चास्मि तत्त्वतः ततो मां तत्त्वतो ज्ञात्वा विशते तत् अनन्तरम् सर्वकर्माणि अपि सदा कुर्वाणो मद्व्यपाश्रया मत्प्रसादात् अवाप्नोति शाश्वतं पदम् अव्ययम् चेतसा सर्वकर्माणि मयि सन्न्यस्य पत्परा बुद्धियोगम् उपाश्रित्य मच्चित्ता सततं भवा मच्चित्ता सर्वदुर्गाणि मत्प्रसादात् तरिष्यसि अथ चेत्त्वम् अहङ्कारं न शोष्यसि विनक्ष्यसि यद् अहङ्कारम् आश्रित्य नो योत्स्व इति मन्यसे मिथ्येष्व्यवास्यास्ते प्राकृतिस्त्वं नियोक्ष्यति स्वभावजेन कौन्तेय निबद्धास्तेन कर्मणा कर्तुं नेच्छसि उन्मोहात् करिष्यसि अवासोपितात् ईश्वरः सर्वभूतानां हृदयदेशे अर्जुन तिष्ठति ब्राह्मण्य सर्वभूतानि यन्त्रारूढानि मायया तम् एव शरणं गच्छ सर्वभावेन भारत तत्प्रसादात् परं शान्तिं स्थानं प्राप्स्यसि शाश्वतम् एवरीबडी लाउडली नाउ इति ते ज्ञानम् अख्यातं गुह्यात् गुह्यतरं मया विस्मृत्यशेषेण यथेच्छसि तथा कुरु सर्वगुह्यतमं भूया शृणु मे परमं वचः इष्टो मे विदितम् इति ततो वक्ष्यामि ते हितम् मन्मना भव मद्भक्तो मद्याजी मां नमस्कुरु माम् एवष्यसि सत्यं ते प्रतिजाने प्रियोऽसि मे सर्वधर्मं परित्याग मामेकं शरणं व्रज अहं त्वं सर्वपापेभ्यो मोक्षयिष्यामि मा शुचः इदं ते न तपस्कस्य न भाकतस्य कदाचन न च शुश्रूषवे वाच्या न च मयं यो अभिसायुयति या इदं परमं गुह्यं मद्भक्तेषु अभिदास्यति भक्तिं मयि परं कृत्वा मामेष्यति असंशया न च तस्मान् मनुष्येषु कश्चिन्मे प्रियः कृत्तमा भाविता न च मे तस्मात् अन्या प्रियतरो भुवि अध्यस्येस्ते च ये इमं धर्म्यं संवादम् अव्ययो ज्ञानयज्ञेन तेनाहम् इष्टाशयम् इति मे मति श्रद्धावान् अनुसूयते च शून्यादपि यो नरः सोऽपि मुक्तः शुभाल्लोकान् प्राप्नुयात् पुण्यकर्मणाम् कश्चित् एतच्छ्रुतात् पार्थ त्वयैकाग्रेण चेतसा कश्चित् अज्ञानसम्मोहात् प्राणनस्तु ते धनञ्जय अर्जुन उवाच नष्टो मोहः स्मृतिर्लब्धा तत्प्रसादान् मया च्युता स्थितोऽस्मि गतः सन्देहः करिष्यामि वचनं तव संजय उवाच इति अहं वासुदेवस्य पार्थस्य च महात्मना संवादम् इमम् आश्रवम् अद्भुतं रोमहर्षणम् व्यासप्रसादात् श्रुतवान् एतद् गुह्यम् अहं परम् योगं योगेश्वरः कृष्णात् साक्षात् कथयत स्वयं राजन् संश्रित्य संवादम् इदम् उद्भुतम् केशव अर्जुन पुण्यम्
हृष्यामि च मुहुर्मुहुर् तच्च संश्रित्य रूपा अति अद्भुतं हरे विस्मयो मे महान् राजन् हृष्यामि च पुनः पुनः यत्र योगेश्वर कृष्णो यत्र पार्थ धनुर्धरा तत्र श्रीर्विजयो भूते ध्रुवा नीतिर्मतिर्मम ॐ तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे मोक्षयोगो नाम अष्टादशोऽध्यायः। ॐ तत्सत्।